चिद्व्योमस्फारनाद रुचिविसरलसद्बिन्दुवक्त्रोर्मिमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृदोङ्कारशुण्डक्रियादृक् दन्त्याश्रूयं हठात्वः प्रदहतु दुरितं शक्तिजन्मा गणेशः। यः स्वामिचरणः अस्माभिः चतुश्लोकपर्यन्तं विचारितम्। इदानीं व्याससूत्रमिदं नेत्रं विदुषां ब्रह्मदर्शने पूर्वाचार्यैः कलुषितं कण्ठेन श्रीकण्ठेन प्रसाद्यते। अस्य श्लोकस्य अद्य विचारः भविष्यति। जी। पृष्ठसङ्ख्या ज्ञापयितुं शक्यते? जी स्वामिचरणः, पृष्ठसङ्ख्या अस्ति PDF इत्यस्य 17 अस्ति, पुस्तके 60 अस्ति। 60 पृष्ठे स्वामिचरणः इदानीं कृतं। अथ एतद्भाष्य निर्वाणोपयुक्त निखिल उपनिषदर्थ प्रबोध प्रदातारम् आत्मीयं विद्यागुरुं नमस्करोति। नम इति ते संभवतया के कल्याण देव इति नामधेयः। कल्याण गुरवे नमः। अस्य कल्याण गुरवे नमः इति प्रोक्तम्। नानाविधान् नानाप्रकारान् परस्पर विरुद्धार्थत्वेन अवभासमानान् आगमान् वेदान्तान् विधातुम् अविरुद्धर्थोपदेशेन प्रसादयितुं शीलमस्येति नानागम विधायी। जी। नानागम नो चेत् तत्र नानाविधानां विधाने सति सर्वेषु सर्वत्र च पौरोपर्यविरोधे सति कश्चित् असमञ्जसः स्यात्। जी। अतः एव नानाविधायी इत्यत्र अस्य विशिष्टो अर्थः स्वीक्रियते, ताच्छील्ये अर्थे स्वीकृतम्। अविरुद्ध अर्थोपदेशेन अर्थात नानाविध अर्थपरान् आगमान् अविरुद्धार्थोपदेशेन तान् समन्वीय अविदार्थोपदेशेन प्रसादयितुं शीलम् अस्येति नानागम विधायी। तो ये तात्शिल्यम अत्र णिनि तात्शिल्य इत्यत्र णिनिः तात्शिल्य इति णिनि प्रत्ययः। सुपि इति अनुवृत्तौ पुनः सुपग्रहणेन केवलस्यैव उपसर्गस्य व्यावृत्तिः। जी। एवं तात्शिल्य प्रतिपादनात् सर्वेषां वेदान्तानाम् अविरोधेन शिवे तात्पर्यम् उपदिश्य लोकान् अनुग्रहीतुम् अवतीर्ण इति व्यज्यते। कैवल्यस्य मुक्तेः कल्पतरुरिव कल्पतरुः। यथा कल्पतरुः अर्थिनाम् अमोघाविगमनः तथा कैवल्यार्थिनाम् अयम् इति साम्यम्। अयम् आगमः, अयम् ग्रन्थः। तो कल्पतरु अर्थिनाम् अमोघा कल्पतरुं येनापि कामनया कल्पतरुम् उपभ्रजन्ति तेषां तत्तत्तविष्टं फलति वितरति। एवमेव कैवल्यार्थिनाम् इयम् इति सामान्यम्। प्रसिद्ध कल्पतरु भोग्यवस्त्वादिरूप क्षुद्रफलार्थिनाम् एव अमोघाविगमनः। तो अत्र कल्पतरुः और अस्मिन् शास्त्रे अस्मिन् ग्रन्थे को भेदः, किं चात्र वैशिष्ट्यं कल्पतरुम् अपेक्ष्य? कल्पतरुः भोग्यवस्त्वादि क्षुद्र फलार्थिनामेव अमोघाविगमनः। ये कल्पतरुं क्षुद्र एक सिक्चंदन वनितादि
कामुकाः कल्पतरुम् उपव्रजन्ति तेभ्यः तावदेकफलं प्राप्यते। किन्तु अयं तु कैवल्यरूपमहाफलार्थिनाम् इति तत उत्कर्षश्चेति रूपकविशेषस्तदुत्थापितव्य व्यतिरेकालङ्कारो वा। तो अत्र कैवल्यरूपमहाफलार्थिनाम् इति तु उत्कर्षरूपः अस्य ग्रन्थस्य। तो रूपकविशेष विशेषः तदुत्थापित व्यतिरेकालङ्कारो वा। अत्र व्यतिरेकालङ्कारः अर्थात् कल्पतरुम् अपि विशिंशति। कल्पतरोरपि उत्कृष्टत्वम् अस्य ग्रन्थस्य वर्तते। जी, व्यतिरेके उपमेयस्य उपमानादपि अतिशयः भवति। अच्छा, व्यतिरेके उपमेयस्य उपमानातिशयं भवति स्वामी। उपमानात् क्षयं भवति। ननु अयं स्वयं केवलकैवल्यप्रदः न तु भोगस्त्वर्थिना तत्प्रद इति न प्रसिद्धकल्पतरोरस्य उत्कर्ष इत्याशङ्क्य तत्प्रदत्वमपि दर्शयति कल्याणगुरवे। महाकैवल्यफलदातृत्वात् कदाचित् ऐहिकं फलं वितरितुं सामर्थ्यं नास्ति, अत एव कल्पतरोः साम्यतां नास्ति इति शङ्काम् आवहत् इति कृत्वा अयं स्वयं कैवल्यफलप्रदः कल्याणम् अर्थीनाम् ऐहिकामुष्मिक भोगादिरूपम् अभ्युदयफलं कुर्वन्ति इति कल्याणाः। कल्याणशब्दात् तत्करोति इति इण्यन्तात् पचादि अच् तेषां गुरवः। कल्याणगुरवः कल्याणः तत्र कल्याणं भवति भरि भरि कल्याणे भद्रं भद्रं कुर्वन्ति। यद्वा कल्याणं करोति इति इण्यन्तात् पचादि अच् तेषां गुरवः यं यं लोकं मनसा संविभाति प्रशुद्धसत्तः कामयते यांश्च कामान् तं तं लोकं जायते तांश्च कामान् तस्मादात्मज्ञं ह्यर्जयेत् भूतिकामा इति श्रुतिः। ये श्रुति मन्ये प्रश्नोपनिषद वर्तते, मुण्डकोपनिषद मुण्डकश्रुतिः वर्तते। जी स्वामी। इति श्रुतेः अस्य शिष्या अपि परमेश्वरस्य साक्षात्कारवत्तया स्वपूजकेभ्यः सर्वाणि अभ्युदयफलानि प्रयच्छन्ति। अस्य तत्प्रदत्ते तु किं वक्तव्यम् इति भावः। तो तस्मादात्मज्ञं वर्चेत् भूतिकामः भूतिकामः आत्माज्ञम् आत्मज्ञं समर्जयेत्। तो भूतिकामः भूति यस्य उपासना समर्जनादिभिः विभूतयः प्राप्यन्ते, तो तस्य समर्जनेन प्रसादनेन महाकैवल्यमपि प्राप्यते इत्यत्र किं वक्तव्यम् इति श्रुतेरस्य शिष्याः अपि परमेश्वरसाक्षात्कारवत्तया स्वपूजकेभ्यः सर्वाणि फलानि सर्वाणि अभ्युदयफलानि प्रयच्छन्ति। अस्य तत्प्रदत्तत्वे तु प्रदत्तत्वे किं वक्तव्यम् इति भावः। निःश्रेयसफलस्य प्रदत्तत्वे अपि किं वक्तव्यम्। कल्याणाय गुरव इति समानाधिकरणसमासो वा। वैकल्पिकेन कल्याणगुरुः कल्याणाय ये कल्याणाय गुरवः इति समानाधिकरणसमासो वा। यद्वा कैवल्यप्रदत्व उपयोगी ज्ञानभक्तिवैराग्यादि कल्याणगुणसमृद्धिप्रतिपादनार्थो वा अयं कल्याणशब्दो मत्वर्थीया अच प्रत्ययान्तः अथवा यस्य गुरोरभिगमनमात्रेण शिष्याणाम् आनन्दादि उपलब्धिर्ज्ञानोदयश्च भवति स कल्याणगुरुः। तत्र अस्य व्युत्पत्तिकोऽपि अर्थः कल्याणगुरुः इति पदस्य प्रदत्तम्। तथा प्रसिद्धेः अनेन श्लोकेन शिवशास्त्रप्रचारणार्थ शिवावताररूपाणाम् अष्टाविंशतेः योगाचार्याणाम् आद्यस्य श्वेताचार्यस्य नमस्कारः क्रियते। श्वेताचार्यः मन्ये कति शितिकण्ठाचार्य इत्यपि वा भवति। यद्वा श्वेताचार्यः श्वेताचार्यः श्वेताश्वतर उपनिषद् इत्यस्य
प्रणेता आचार्यः वर्तते इति कस्मिंश्चित् प्रकीर्णे ग्रन्थे अस्माभिरधीतम्। जी स्वामी जी। श्वेताश्वतर उपनिषदः शिवपरः, तो तत्र तस्य प्रणेता श्वेताचार्यः। तो एतेषां परंपरा श्वेताचार्यम् आरभ्य और अप्पय्य दीक्षित पर्यन्तं विद्यते। जी तस्मिन् पक्षे नानागम विधायिन इत्यस्य नानाविध पाशुपदादि आगम निर्मात्र इत्यर्थः। अन्यतमान द्वितीयो नमः शब्द आदरार्थः। जी। नमो नमो हिरण्यवाहवे सेनान्ये दिशांच दिशांच पदये। पदये न इत्यादिवत्। जी अथवा उत्तरार्धेन आश्रमगुरुर्नमस्कारः क्रियते। ठीक है। प्रथमेन नमस्कारेण कल्याणगुरुः और द्वितीयेन आश्रमगुरुः नमस्क्रियते। जी अथाचार्यः स्वचिकीर्षितस्य भाष्यस्य भाष्यन्तरेभ्यः अतिशयम् आविष्कुर्वन्नेकं कुर्वन् एव चिकीर्षितं प्रतिजानीते। व्यास इति इदानीम् अस्य ग्रन्थारम्भहेतुः अत्र व्यास इत्यनेन आचार्यः स्वचिकीर्षितस्य भाष्यस्य भाष्यान्तरेभ्यः अतिशयम् आविष्कुर्वन्नेव तत्र अन्येभ्यः भाष्यान्तरेभ्यः अस्माकम् अस्य श्रीकण्ठभाष्यस्य कियद् वैशिष्ट्यम् इति ज्ञापयितुं विचिकीर्षितं चिकीर्षितं प्रतिजानीते। चिकीर्षितं ये प्रारीप्सितं वर्तमानग्रन्थः तं प्रतिजानीते। इदं व्याख्यास्यमानतया बुद्धिसन्निहितं व्याससूत्रम्। तो व्याससूत्राणि मनसि निधाय एव व्याख्यान टीका टिप्पणादौ प्रवृत्तिर्भवति। अत एव बुद्धिसन्निहितं व्याससूत्रम्। जी जातौ एकवचनं व्यासप्रणीतं सूत्रजातं व्याससूत्रम्। हम्म। विदुषां हाँ जी सांग सांग सशिरस्क वेदाध्ययनेन आपाततो अधिगत ब्रह्मस्वरूपाणां ब्रह्मदर्शने ब्रह्मणो दर्शने इदम् इत्थं भूतम् इति परिच्छेदात्मके निर्णये नेत्रं घटादि परिच्छेदे नेत्रमिव निरपेक्षकारणम् इति पूर्वार्धस्य अर्थः। पूर्वार्धस्य अर्थः। व्याससूत्रमिदं नेत्रं विदुषां ब्रह्मदर्शने इत्यस्य। व्याससूत्रमिदं नेत्रम्। जी समीचीनं। विदुषां ब्रह्म। व्याससूत्रमिदं व्याससूत्रं तत्र एक जातौ एकवचनम् इत्यनेन सूत्रम् और ब्रह्मदर्शने ब्रह्मणो दर्शने इदम् इत्थं भूतम् इति परिच्छेदात्मके निर्णये नेत्रं घटादि परिच्छेदे नेत्रमिव निरपेक्ष कारणम् पूर्वार्थस्य अर्थः। जी समीचीनं। नेत्रत्वारोपरूपेण तत्र नेतृत्व। रूपकालंकारेण व्याख्यान व्याख्यान साध्य अत्यंत अप्रतीत अध्याहार गौण लक्षण विपरिणाम व्यवधारणादि विकल्पनादि क्लेशयुक्तेभ्यो जैमनी सूत्रेभ्यः उत्कर्ष रूपो व्यतिरेकालंकारो व्यज्यते। इतरेभ्यः अर्थात अत्र जैमिनी इत्यादि सूत्रेषु सूत्रकालुष्यम् अत्र प्रतिपादितम्। व्याख्यान साध्य अत्यंत अप्रतीत अध्याहार तत्र व्याख्यान साध्यं सूत्रस्य जैमिनी सूत्राणां स्वातन्त्र्येण अर्थः न लगति। केवलं सूत्र तत्र सूत्रस्य लक्षणमेव न भवति। सारवद् विश्रुतो मुखम् इति कृत्वा सूत्रलक्षणानि कानि सन्ति? जी अस्य अस्तोभमनवद्यं च सूत्रं सूत्रविदुः। सूत्रं सूत्रविदो विदुः अल्पाक्षरमसन्दिग्धम्। तो तत्र संदिग्ध पक्षः प्रति सूत्रस्य व्याख्यान और तत्र व्याख्यान साध्य अत्यंत अप्रतीत अध्याहार गौणलक्षणाय अध्याहारेण पूर्वतरेभ्यः सूत्रेभ्यः किमपि अध्याह्रियते और तत्र समन्वयः भवति। तो एवं अध्याहार
अध्याहार गौण लक्षण, गौण और लक्षण विपरिणाम व्यवधारण व्यवधारण विकल्पनादि क्लेशः अत्र भवति। अतएव जैमिनी सूत्राणां सूत्रादिभ्यः अस्य ब्रह्मसूत्रस्य उत्कृष्टत्वम्। जी शास्त्र। अस्य अग्रे शास्त्रार्थः भविष्यति। तत्र त्रिधा पक्षः वर्तते। एकस्तु एक एव मीमांसा वर्तते। तत्र पौर्वापर्य पूर्वमीमांसा उत्तरमीमांसा इति भेदः पुरस्तात् प्रपञ्चितः। द्वितीये पक्षे आनन्तर्ये पूर्वमीमांसाम् अधीत्य एव उत्तरमीमांसायाम् अधिकारः भवति। जी और तृतीये पक्षे भवति यथा स्मदादीनां पक्षः भवति, तो तत्र पूर्वमेषु सत्सु समादिषु सत्सु यद्वात्र भगवतः ईश्वरेण अनुग्रहीतानां पूर्वमीमांसा धर्मज्ञानानन्तरं पश्चाच्च ब्रह्म जिज्ञासितुं शक्यः। धर्मज्ञानात् पूर्वं और धर्मज्ञानात् पश्चात् वा ब्रह्म जिज्ञासा शक्यते। तो अतएव जैमिनी सूत्राणाम् अत्र यत् उत्कर्षरूपो व्यतिरेकालङ्कारः यत् वर्तते, तत्र जैमिनी सूत्राणाम् एव एकस्तु स्वातन्त्र्येण पुरुषार्थप्रापकत्वाभावः, द्वितीयः कर्मोपासनादिभिः चित्तैकाग्रता सम्पादनाय कर्तव्याशय विशुद्धिद्वारा उत्तरमीमांसायाम् अधिकार संपादने सति उत्तरमीमांसायाः प्रतिपाद्ये प्रवेशकत्वं तत् अन्यथापि भगवतः आराधनया परमेश्वरस्य प्रसादेन स्वयं सिद्ध्यति। अतएव जैमिनी सूत्रादिभ्य उत्कर्षरूपो व्यतिलेकालङ्कारो विद्यते। तथा भूतानि जैमिन्यादि सूत्राणि। सूत्राणि तत्र स्थाली ये किं निमात्र किं वर्तते, नहीं निंद्यं निंदितुं निंदा प्रवर्तते, किंतु सत्यं स्तोतुं निंदा प्रवर्तते। हाँ, जी नहीं निंदा स्तुत्यं स्तोतुं निंदा प्रवर्तते, नहीं निंदा निंद्यं निंदितुं निंदा वर्तते। रामचंद्र महाभागा। एवम् आचार्य, परपक्ष खंडने नास्ति तात्पर्यं, स्वपक्ष मण्डने एव तात्पर्यं सर्वत्र भवति आचार्य। तथा भूतानि जैमिन्यादि सूत्राणि तत्र स्थालीपुरादन्यायेन जैमिनी सूत्रेषु क्लिष्ट अध्याहारादि स्थलानि उदाह्रियन्ते। इदानीं पूर्वं यत् प्रतिज्ञातम् जी समीचरणः उपोद्बलकत्वेन जैमिनीय नये कियत् किं सावध्यम् इति अत्र प्रस्तौति। जी समीचरणः इदानीं द्विवेदी गुरवः प्रयत्यन्ते तेषां जी उत्कर्षरूपो व्यतिरेकालङ्कारो व्यज्यते तथा भूतानि जैमिन्यादि सूत्राणि। तत्र स्थालीपुलाकन्यायेन जी नारायण। तत्र स्थालीपुलाकन्यायेन जैमिनी सूत्रेषु क्लिष्टाध्याहारादिस्थलानि उदाह्रियन्ते। जैमिनी सूत्रे यत् पुरा प्रोक्तम् अनेन तत्र सात् अत्यन्त अध्याहार गौणलक्षण विपरिणाम व्यवधारणादि विकल्पानाम् इदानीं तत्र पुरा केवलं स्थालीपुलाकन्यायेन एतानि उदाहरितानि सन्ति। स्थालीपुलाकन्यायः ज्ञायते? जी यथा एकमेव ओदनस्य अंशः गृहीत्वा तो तद्वद् स्थालीपुलाकन्यायेन पुरा यत् प्रोक्तम् इदानीं क्लिष्टाध्याहारादि स्थलानि उदाह्रियन्ते। प्राशित्रभक्षणार्थं गृहीतस्य हविशेषस्य दैवान्नाशे तदर्थं पुनरपि हविशेषात् ग्राह्यम् इति प्राप्ते तत्र कस्मिंश्चित् ये अस्मिन् प्लैषणायाम् अध्येषणायां प्राशित्रभक्षणार्थं हविशेषः गृह्यते। यदि हवि
दैववशात् नष्टं जी तर्हि किं कुर्यात् तदर्थं पुनरपि हविशेषात् ग्राह्यम् इति प्राप्ते तो हविशेषात् पुनः प्राशित्र भक्षणार्थं या हविः आदत्तं पुरा तां हविं सा पुनः सा हविः ग्राह्यम् यदि प्राप्ते स्थितस्य शेषस्य इडाभक्षणादि प्रतिपत्त्यन्तराय विरुद्धत्वात् प्रतिपत्तिकर्मणां यज्ञोपयुक्त अशेष यज्ञोपयुक्त यज्ञोपयुक्त शेषैराकीर्णस्य आकीर्णस्य शेषैराकीर्णस्य यज्ञदेशस्य विविक्ततापादनरूप विशिष्टप्रयोजनकारणत्वात् तस्य च प्रयोजनस्य प्रतिपाद्या अनाशेनापि सिद्धत्वात् प्रतिपाद्यशेषनाशे तदाश्रयाणां प्राशित्रभक्षणादिकर्मणां लोप एव इति निर्णयार्थं प्रवृत्तस्य अधिकरणस्य इदं सूत्रम् अपिवा शेषभाजां स्यात् विशिष्ट कारणत्वात् तो अपिवा की वैकल्पिकेन तो ये अपिवा इति वैकल्पिकम् अपि भवति और तत्र व्याख्यान साध्यं बहु वर्तते स्वातन्त्र्येता सूत्राणां सारवद्विश्रुतो मुख इति सूत्राणां जैमिनीय सूत्राणां तद्वद् सरलतया अर्थः न लगति जी अग्रे पठ्यताम् उत्कर्षरूपो दैवान् अत्र एकम् अस्मिन् सूत्रे अपि वा शेषभाजां स्याद् विशिष्टकारणत्वात् इति अत्र ये प्राशित्रभक्षणादौ यदि स्वीकृतस्य हविषः नाशः भवति तर्हि तत् किं तत्र प्राशित्र हविः तत्र प्राशितभक्षणं विनापि कर्म सम्पन्नं भवति यद्वा पुनः तत्र हविः पुनरादेया वा भवति इत्यादिषु अत्र बहु अस्पष्टत्वं वर्तते जी स्वामिचरण कस्मिंश्चित् यागे एवं भवति वा स्वामिचरण हाँ शेषभाजां प्राशित्रभक्षणं कस्मिंश्चित् यज्ञाङ्गत्वेन भवति किन्तु अत्र सूत्रे दैवात् तन्नाशे तदर्थं पुनरपि हविशेषात् ग्राह्यम् जी अपि वा शेषभाजां स्यात् विशिष्टकारणत्वात् इति तत्र शेषभाजां लोपः इत्यध्याहारः अपि वा शेषभाजां लोपः इति लोप इति पदस्य पूर्वस्मात् सूत्रात् अध्याहारः क्रियते अयमति क्लिष्टः यथा प्राञ्जलः सूत्राणां भवति अर्थः सम्यक् अर्थावगतिः स्यात् सूत्राणां तद्वत् अत्र ये उदाहरणमात्रम् अत्र प्रस्तुतं ये अस्य जैमिनीयसूत्रेभ्यः ब्रह्मसूत्राणां वैशिष्ट्यं प्रतिपादयितुम् एवं अस्य विस्तरः वर्तते यद्वा स्वशिष्यान् तत्र स्थापयितुं स्वशिष्टान् निष्ठापयितुम् एवम् उपक्रमः नो चेत् यः अपि वर्तते नियमः कणाद यदि सर्वज्ञः गौतमः नास्ति इति का प्रमा जी तो अत्र यस्य जैमिनी यत्र जैमिनीययोग्यः इति नास्ति प्रसङ्गः जैमिनीयपक्षे किन्तु तत्र सूत्राणां यत् आदौ प्रोक्तं किं भाष्यैः व्याससूत्रमिदं नेत्रं विदुषां ब्रह्मदर्शने तो ब्रह्मदर्शनं स्वातन्त्र्येण मीमांसाद्वयोः पौर्वापर्य सम्बद्धयोः ब्रह्मदर्शने किं भवति तत्र ब्रह्मदर्शने नेत्रं तत्र उपलब्धिस्थानं तत् न भवति यतोहि जैमिनीयदर्शने ये व्याख्यानसाध्य अत्यन्त अप्रतीत अध्याहार गौणलक्षणः विपरिणाम व्यवैकति सन्ति आदि
यत्र जैमिनीयेभ्यः ब्रह्मसूत्राणाम् उत्कृष्टत्वं ज्ञापयितुम् आदौ जैमिनीसूत्रादिभ्यः उत्कर्षं ज्ञापयितुं व्यतिरेकालङ्कार विधौ जैमिनीयसूत्राणां ब्रह्मसूत्रम् अपेक्ष्य किञ्चित् अपकृष्टत्वं ज्ञाप्यते। तथा भूतानि जैमिन्यादिसूत्राणि परकेतु जातम् अस्य गिराभक्षणा इति अपि वा शेषभाजां स्यात् विशिष्टकारणत्वात् प्रशेषभाजां लोप इत्याध्यारः अयम् इति अत्र लोप इति अध्यारः अयम् अतिक्लिष्टः। न हि अयं पदान्तरसमभिप्याः व्यवहारवत् सूत्रात् सूत्रतात्पर्यनिर्णयात् लभ्यते। यद् अध्याहारः भवति उपरि अध्याहारः भवति प्राक् कडारादैका संज्ञा कडाराकर्मधारये इति पर्यन्तम् अस्य अध्याहारः भवति। कारके ध्रुवोपाये पादानां भीत्रार्थानां भवेतु पराजयरसोढः एतेषां सूत्राणां सर्वत्र कारके इति पदस्य अध्याहारः भवति। तो तादृश अध्याहारः सूत्रतात्पर्यनिर्णयात् एव लभ्यते। यदानीं तत्र सूत्राणां पाठप्रसङ्गे कारकप्रकरणं चलति, कारकप्रकरणे एवं वर्तते इति नात्र किमपि क्लिष्टत्वं, किन्तु तद्वद् जैमिनीयानां सूत्रे नास्ति। अच्छा अयमति क्लिष्टः। न हि अयं पदान्तरसमभित्याहारात् व्यवहारवत् पदान्तरसमभिव्यवहारवत् सूत्रतात्पर्यनिर्णयात् लप्यते। सूत्रोक्त पूर्वपक्ष निराकरणार्थतया अधिकरणान्तरेषु दृष्टस्यापि वा शब्दस्य दर्शनेन पूर्वपक्षसूत्रस्य च अदर्शनेन विशिष्टकारणत्वादिति हेतोः अनभिव्यक्तार्थत्वेन ततस्तत्तात्पर्यस्य निर्णेतुम् अशक्यत्वात् जी नापि द्वितीया युक्ति दीयते नापि पूर्वाधिकरण सूत्र तात्पर्यलोचन सूत्रपर्यालोचना तल्लभ्यते। ये भवता ये सूत्र तात्पर्य निर्णयात् पदांतर समभिभ्याः व्यवहारात् यद् लभ्यते तत् सूत्र पूर्वाधिकरण सूत्र पर्यालोचनात् तत्र किम् अध्याहारः न लभ्यते। पूर्वाधिकरणे प्रधानार्थाौ विरपचारे प्रधानार्थाौ ये स्पष्टत्र प्रधानार्थौ अवत्तहवि अपचारे प्रधानार्थादेव अत्तहविः अपचारे प्रधानार्थे इडा प्राशित्रभक्षणादि पक्षे यदानीं हविः नश्यति तदानीं किं करणीयम् इति वीप्सायां शेषाद् शेषाद् अवधेयम् इति एकात् शेषात् हविशेषं भवति। तो इदानीं प्राशित्रभक्षणे हविः नष्टा तो शेषात् हविः या पूर्वम् अवशिष्टा हविः तस्मादादेयम् इति निर्देशः शेषाद् व्यवधाननाशे स्यात् तदर्थत्वात् इति जैमिनी सूत्रं वर्तते। तो जैमिनी सूत्रे शेषाद् व्यवधाननाशे स्यात् तदर्थत्वात् इति शेषाद् अवधेयम् इति सूत्रेण पूर्वपक्षं परिगृह्य निर्देशाद् वा अन्यत् आगमयेत् इति सूत्रेण मध्यात् पूर्वार्धात् अवधेयम् इति निर्देशात् प्रधानार्धं मध्यपूर्व अर्धाभ्याम् अवत्तस्य हविषः तस्य नष्टत्वात् तदर्थं हविरन्तरं संपादनीयम् इति सिद्धान्तितम्। किन्तु पुरा यत् प्रोक्तं तद् महत् अयम् अतिक्लिष्टः सारवद्विश्रुतो मुखत्वम् अत्र सूत्रलक्षणं येति। तत्र सिद्धान्तानुसरणे शेषभाजाम् अर्थेन हविरन्तरम् आगमयितव्यम् इति पूर्वपक्षानुसरणे
तेषाम् अर्थेन शेषाद् अवदेयम् इति चाध्याहारो लभ्यते न तु लोपैति। शेषभाजाम् इत्यस्य सम्बन्धाकाङ्क्षायामपि पूर्वाधिकरण पूर्वपक्ष सिद्धांत साध्ययोः अन्यतरस्य एव अध्याहारो लभ्यते। तो शेषभाजाम् इति पदे ये शेषाद् अवनाशे शेषभाजाम् अत्र शेषभाजाम् लोप इति अध्याहारः। यत्र शेषभाजाम् इत्यस्य सम्बन्धाकाङ्क्षायामपि पूर्वाधिकरण पूर्वपक्ष सिद्धांत साध्ययोः अन्यतरस्यैव अध्याहारो लभ्यते। निर्देशात् शेषभक्षो अन्ययी इत्यादि उत्तरसूत्राणां निर्देशात् अत्र पूर्वं येभ्यः सूत्रेभ्यः अध्याहारः क्रियते तेभ्यः निर्देशात् शेषभक्षो अन्यैः सूत्राणां हविः शेषभक्षणकर्तृविचारार्थत्वेन ततो अध्याहार्य विशेषता लाभ संबंधात् लाभ असंभवात्। सूत्राणां हविशेषभक्षणकर्तृविचारार्थत्वेन ततो अध्याहार्य विशेष लाभः संभवात्। तो अध्याहार्य विशेषस्य ततः लाभः न भवति। तस्मात् चतुर्थाध्याये निर्णीतं प्रतिपत्तिकर्मणाम् अप्रयोजकत्वं विद्यमान विशेषस्य प्रतिपत्त्यन्तरावरुद्धत्वं च आलोच्य एव कर्तव्यो अयम् अध्याहारो अतिक्लिष्टः। तो एतावता क्लिष्टत्वम् एव तावत् विशदायितं। पाणिनि सूत्रं नेत्रं ब्रह्मदर्शने इत्यत्र अन्येषां किम् अन्येषामेव सूत्राणां जैमिनीय सूत्राणाम् अत्र व्यावर्तनं स्यात् इति पाठम्। व्याससूत्रमिदं नेत्रं विदुषां ब्रह्मदर्शने उत्तरमीमांसायाः प्रसंगे सति अत्र पूर्वमीमांसायाः तत्र क्लिष्टत्वादि दोषान् अनुद्य तस्य निराकरणं क्रियते। तो अनेन सूच्यते अथाचार्यः अनेन एवं सूच्यते यत् यत् अस्माकम् आचार्यैः लिखितं समादिषु सत्सु धर्मजिज्ञासायाः पूर्वं पश्चाच्च ब्रह्म जिज्ञासितुं शक्यः। धर्म पूर्वमीमांसा नैरपेक्षेणैव स्वातन्त्र्येणैव उत्तरमीमांसा पक्षम् आदाय ब्रह्म जिज्ञासा संभवति। जी सच। अच्छा तत्र सिद्धान्तानुसारेण शेषभाजामर्थेन अविरन्तत्व एतावता अस्य तत् अतीव क्लिष्टम् इति अस्मिन् राद्धान्तितम्। जी शेषभाजाम् इति सम्बन्धाकाङ्क्षायामपि पूर्वाधिकरण पूर्वपक्ष सिद्धान्त पूर्वपक्ष सिद्धान्तसाध्ययोः अन्यतरस्यैव अध्याहारो लभ्यते। जी निर्देशात् शेषभक्षोऽन्यैः इत्यादि उत्तरसूत्राणाम् अविशेषभक्षणकर्तृविचारार्थत्वेन ततः अध्याहार्य विशेष लाभासंभवात्। तस्मात् चतुर्थाध्याये निर्णीतं कर्मणाम् अप्रयोजकत्वं विद्यमानशेषस्य प्रतिपत्त्यान्तरा अवरुद्धत्वं चालोच्यैव कर्तव्यो अयम् अध्याहारो अतिक्लिष्टः। आदित्यादीनाम् अयनादिषु संवत्सरसत्रेषु अहर्गणत्वसामान्यात् द्वादशाः विद्यान्त प्राप्तौ संवत्सरसत्रत्वाद् अन्तरङ्गसादृश्यात् गवामयन अयनात् गवाम् अयन विध्यन्त गवाम् अयन विधि तावत्पर्यन्तं निर्णयार्थं प्रवृत्तस्य अधिकरणस्य सूत्रं गव्यस्य च तदादिषु इति अत्र गव्यशब्दो न गवाम् अयनस्य वाचकः। गोपयसोर्यद् इति गोशब्दादिद्वारा गोशब्दाद् विकार अवयवोरेव यत् प्रत्ययस्मरणात् गोपयसोर्यत् अस्मिन् यत् प्रत्ययः भवति। अतएव गव्यशब्दः
न गवाम् अयनस्य वाचकः अतो गोविकारादिवाचिनो गव्यशब्दस्यत्र गावो वा एतत् तत् सत्रमास सत्रमासते इत्यर्थवाद कल्पित गो संबंधित्व सादृश्यात् गवामयने गौणी वृत्तिः गौणीवृत्ति गवामयने अस्य कस्य गव्य शब्दस्य गवामयने गौणी वृत्तिः और यत् प्रत्यय स्मरणात् गो विकारादिवाचिनो गव्य शब्दस्य अत्र गावो वा एतत् सत्रमासते इत्यत्र एकविंशति मनुब्रूयात् प्रतिष्ठा कामस्य इत्यादि इत्यादि सामिधेनी विवृद्धिः श्रुतौ आगमयितव्यानां श्रुतौ आगमयितव्यानां सर्वासां ऋचां अन्ते निवेशः अन्ते तु बादरायण इति न्यायात् यदि ये स्पष्टं न एकविंशति मणिब्रूयात् प्रतिष्ठा कामस्य प्रतिष्ठा कामः एकविंशति अस्य गवामयने गौणीवृत्ति एकविंशति मनुब्रूयात् प्रतिष्ठा कामस्य इत्यादि सामिधेनी विवृद्धिः ये सामिधेनी विवृद्धिः श्रुतौ अवगमयितव्यानां सर्वासां ऋचान्ते निवेशः अन्ते तु बादरायण इति जैमिनीय सूत्रे न्यायात् यदि तु इयं सामिध्यमानवती असौ समिध्यवती अस्मिन् समिध्यति यदन्तरा तद्धाह्या इति श्रुत्यात् द्यावा पृथिवी संस्तुतयोः समिध्यमानवती समिद्धवत्योर्मध्ये धाय्यानां विधानम् अनुमीयते तदा सर्वासामपि आगमयितव्यानां ऋचानां तयोर्मध्ये निवेशः एकविंशतीनां पाय्यसान्नय्य निकाय्य निधाय्य मान ये किमते मान हविर निवास सामिधेनीषु इति ये तृतीय अध्याये सूत्रे वर्तते पाणिनीय सूत्रे व्याकरण स्मृत्या सर्वासां सामिधेनीनां धाय्या शब्दवाच्यत्वावगमेन धाय्या शब्दस्य सामधेनीयन्तर्गत कतिपय ऋग्विशेष वाचित्वाभावात् इति प्राप्तौ सामिधेनी अंतर्गतासु अपि पृथुपाजवत्यौ धाय्ये भवतः मानवी ऋचौ धाय्ये कुर्यात् ये धाय्य इति अत्र धाय्या शब्दस्य ये किं भवति धाय्या शब्दवाच्यत्वावगमः पाय्य सान्नाय्य निकाय धाय्य मान हविः निवास सामिधेनी इत्यादि अस्मिन् सूत्रे सर्वासां सामिधेनीनां धाय्या शब्दवाच्यत्वं धाय्या शब्दः एभ्यः प्राप्यते तत्र सामिधेनी अंतर्गत कतिपय ऋग्विशेष वाचित्वाभावात् प्राप्तौ सामिधेनी अंतर्गतासु अपि पृथुपाजवत्यो धाय्ये भवतः मानवी ऋचौ धाय्ये कुर्यात् इत्यादिषु काचित्सु देव ऋक्षु धाय्या शब्द प्रयोग दर्शनात् प्रयोगमूले व्याकरणे लाघवार्थं सान्नाय्य अर्थनिर्देशक हविः शब्दरीत्या सामान्य शब्देन अर्थनिर्देश इति उपपत्तेः धाय्या शब्दितानां मध्ये निवेशः अन्यासामन्ते निवेश अर्थात धाय्या शब्दितानां ऋचानां मध्ये निवेशः भवति और अन्यासां यत्र धाय्या शब्दः नास्ति तत्र अन्ते निवेशः इति निर्णयार्थं प्रवृत्तस्य समिध्यमानवतीं समिद्धवतीं चान्तरेण धाय्याः स्युः द्यावा पृथिव्योरन्तराल समर्हणादित्य
समर्हणात् इति अधिकरणस्य इदं गुणसूत्रम् उष्णिक उष्णीककुभोश्चान्ते दर्शनात् इति सूत्रं केचिदेव इदं सूत्रं केचिद् एवं व्याचक्षते। तो एतावता ये अत्र अस्माभिः किं मीमांस्यते बादरायणसूत्राणां जैमिनीय सूत्र प्रवृत्तिभ्यः उत्कृष्टत्वं प्रतिपाद्यते। अग्रे पठ्यताम्। जी। सर्वा समागमयितव्यानां ऋचामन्ते निवेश इति प्रथमपूर्वपक्षनिराकरणे भ्युच्चय युक्तिः अनेन उच्यते। यत्र सामिधेनि विवृद्धया धाय्या शब्दिता न्यूनाक्षरगायत्र्यागमः तथा भूत एव क्वचिद् उदाहरणे दृष्टुभा परिधाति इति श्रूयते। तत्र यदि यथा प्रकृत्या जुहोतैव परिधानीया तदा दृष्टुभित्यनेन धाय्यानन्तरं समिधवत्या जुहोति इति गायत्र्योश्चतुश्चत्वारिंशदेव अक्षराणि इति तद् तद् ऋग् ऋग् तद् ऋग् तद् ऋग्द्वयाभिप्रायेण दृष्टुभा परिदधाति इति उपपद्यते। अक्षरसंख्यासाम्यात् यदि तत्रान्ते धाय्या निवेशः तदा अयम् अर्थवादो अनुपपन्नः स्यात् इति। अन्ये तु अन्यथा व्याचक्षते। अधाय्या शब्दितानाम् अपि मध्ये निवेश इति द्वितीय पूर्वपक्ष निराकरणे अभ्युचय युक्तिः अनेन उच्यते। वैधातवीयायाम् अग्ने वीते वाजिना त्रिषधस्ते इति धाय्या शब्दिताधिका समिधेन्याम्नाता तत्र दृष्टुभा परिदधाति इति श्रूयते। यदि धाय्य शब्दितानाम् अपि मध्ये निवेशस्तदा अग्नित्रीते इति त्रिष्टुभोऽपि मध्ये निवेशा त्रिष्टुभा परिदधाति इति श्रवणम् अनुपपन्नं स्यात् इति। उभयथापि त्रिष्टुभश्चान्ते दर्शनादिति सूत्रणीयम्। उष्णिककुभुरित्ययुक्तमेव तस्मात् ककुभाव इत्यस्य ककुभौ इत्यस्य त्रिष्टुभलक्षणा त्रिष्टुभो वा एतद्वीर्ये यद् उष्णिककुभा इत्यर्थवादकल्पितकारणभावसम्बन्धमूला। ज्योतिष्टोमे सौत्ये अहन्यस्ति सवनीयः पशुस्सन्ति च सवनीयाः पुरोडाशाः तत्र तन्त्रिणो धर्माः प्रसंगिण उपकुर्वन्ति इति मर्यादा। एवं सति पशुतन्त्री पुरोडाशाः प्रसंगिणः न तु वैपरीत्यं पशुप्रयोगस्य व्यापित्वात् पुरोडासप्रयोगाणां छिद्राभिधानीय तन्मध्यपातित्वाद् इति प्रतिपादयितुं सूत्रं पशुश्च विप्रकर्षस्तन्त्रमध्ये विधिनातिति तद्यथाश्रुतं विधानात् समर्पणक्षमम्। विप्रकर्षो हि अत्र प्रथमान्तनिर्दिष्टः साध्यत्वेन अवगम्यते। तन्त्रमध्ये विधानं पंचम्यन्तनिर्दिष्टं हेतुतया एवं अन्वयो न संगच्छते। विप्रकर्षो हि अत्र पशोः प्रातरादिकालत्रय सम्बन्धः। स तु वशया प्रातः श्रवणे चरन्ति पुरोडासेन माध्यं दिने श्रवणे अङ्गैः स तु वपया प्रातः सवने चरन्ति पुरोडाशेन माध्यं दिने सवने अंगैस्तृतीय सवना इति प्रत्यक्षवचनसिद्धो न साधनीयः। पुरोडाशानां पशुतन्त्रमध्ये विधानं तु साधनीयं न हेतुतया निर्देशार्थम्। अतः प्रथमपञ्चम्योर्व्यत्यासेन विभक्तिविपरिणामः कार्यः। पशोर्विप्रकर्षात् प्रातरादिकालत्रय व्यापित्वात् पुरोडासानां पशुतन्त्रमध्ये विधिनाम् इति ज्योतिष्टोमे विधानम् इति। ज्योतिष्टोमे अग्निशोमीय सवनीयानुबन्ध्यास्त्रयः पशवः तत्रोपकरणादयः पशुधर्माः किमविशेषेण
सर्वपस्वार्थ उत सवनीयार्थ उत अग्निशोमीय सवनीयार्थ अथवा अग्निशोमीयार्थ एव इति संदेहे ज्योतिष्टोम प्रकरणाम्नातः पशुधर्मास्तद् तद्गृहीतास्सन् तस् तत्र पशुधर्माः तद्गृहीता सन्तः तत्र अनर्थक्याद् अंगेषु पशुषु अवतरन्त अवतरन् अवतरन्तः तत्प्रकरणाविशेषात् तदंग सर्व पश्वर्य पशुवर्था इति प्राप्ते जी प्रकरणविशेषात् तदंग सर्व पशुवर्थाः जी इति प्राप्ते सवनीयान्तर प्रकरणात् तदर्था इति पक्षान्तर परिग्रहार्थमिदं सूत्रम् उल्यः सर्वेषां पशुभिः प्रकरण विशेषाद् इति इदं यथा स्मृतिगृहीतं न तस्य पक्षस्य साधकम् प्रत्युत प्रत्युत प्रथमपक्षसाधकमेव प्रतिभाति अतः अन्यथा करणीयमिदं सूत्रं प्रकरणविशेषात् खलु सर्वेषां तुल्यपशुधर्मः स्यात् असिद्धः प्रकरणविशेषः आग्नेयः पशुरग्निष्टोम आलभ्यत इति औपवश्यत्येहनि सवनीयविधानेन तद् अवान्तर प्रकरणसत्वात् अतः तदर्थ एव इति इयमेव व्यवधारणकल्पना अन्यथा वाक्यार्थप्रतिभासेऽपि प्रमाणान्तरबलेन यदन्यथा वाक्यार्थवर्णनं व्याकरणे तु अत्यन्ता प्रतीति पारिभाषिक पदार्थ ग्रहण दूरस्थानुवृत्ति विपरिणाम योग विभागादि क्लेशः प्रसिद्ध एव नैवं वैयासिकेषु अत्यंत अप्रतीत पारिभाषिक पदार्थ ग्रहणम दूरस्थ अनुवृत्ति विपरिणाम योगः दूरस्थ बहु कस्मिंश्चित् अन्यत्र स्थाने ततः कश्चित् अनुवृत्तिः कृते सति तत्र तस्य नाम क्लेश एव भवति तत् केवलं क्लिष्टत्वम् एव तत् भवति परिणामयोग विभागादि क्लेशः प्रसिद्धः प्रसिद्ध एव नैवं वैयासिकेषु सूत्रेषु क्लेशोऽस्तु एतावता सूत्रत्वम् इति कृत्वा बादरायणसूत्रमिदम् इत्यत्र ब्रह्मसूत्राणाम् अपेक्षया जैमिनीयसूत्राणाम् और केचित् सुस्थलेषु पाणिनीयसूत्राणाम् जी सर यत्र व्याकरणे तु अत्यंत अप्रतीत पारिभाषिक पदार्थ ग्रहण दूरस्थ अनुवृत्ति विपरिणाम योग विभागादि क्लेशः प्रसिद्ध एव ये वैयाकरणानां सूत्रेपि एवं विधः क्लेशः प्रसिद्धः नैवं वैयासिकेषु सूत्रेषु क्लेशोऽस्ति किन्तु एवं विधः क्लेशः वैयासिके सूत्रे न भवति न भवति किन्तु प्रसन्नानि सन्त्येव तानि गम्भीराणि इति स्पष्टो जैमिनीषु सूत्रात् इति इत उत्कर्ष इति प्रसन्नानि सन्ति एव सावधारणं सर्वेषामेव बादरायणां ब्रह्मसूत्राणां प्रतिसूत्रं प्रसादः गाम्भीर्यं च वर्तेते जी समझो वर्ततः जी एवं भूतम एवेदं व्याससूत्र जातं प्राचीनैः व्याख्यातृभिः क्लिष्टाध्याहारादिना कलुषीकृतं ये यत्र आचार्यैः कथं कलुषीकृतं क्लिष्टत्वात् अध्याहारादिभिः यद्वा ये दूरस्थानुवृत्ति इत्यादिभिः तु तत् कलुषीकृतम् प्राचीन व्याख्यातृभिः इति निर्देशात् कस्य स्वामिचरणः सर्वेषामेव व्याख्यानां किम् अत्र रीतिः वर्तते यस्य प्रकरणं स्यात् तस्यैव सर्वो जनाः बहुकारम् इच्छति जी यानी ब्रह्मव्याचिख्यास्य व्याचिख्या सितस्य ब्रह्मसूत्रस्य बहुकारपूर्वकम् अन्यसूत्राणां व्यावर्तनं क्रियते अतः एव अत्र किमपि ये निन्दादिप्रसङ्गः किमपि अतिरिक्तम् एव प्रदीयते जी
एवं भूतं नैव तस्य अध्याहारादिना कलुषीकृतं क्लिष्टत्वेन अध्याहारादिभिः अन्येषां अभिभूत स्वाभाविक प्रसादतां नीतम्। अच्छा ये व्यास सूत्र जातम इदं व्यास सूत्र जातम व्याख्यात्रि प्राचीनैर्व्याख्यातृभिः क्लिष्टाध्याहारेण कलुषीकृतम्। तो येषाम् उपरि या काचन टीका यत् भाष्यं प्राप्यते तस्य श्रीकण्ठ स्वामिनां श्रीकण्ठाचार्यस्य पूर्ववर्तिभिः तत् एवमेव येषामपि सूत्राणां एभ्यः सूत्राणि कलुषायिता। हम्म, तो कलुषायिता सूत्रकाराशय स्थित ऋजु योजना प्रदर्शनेन सम्यक् व्याख्यानेन आविर्भूत स्वाभाविक प्रसादं क्रियते प्रसाद्यते। तत्र प्रसाद्यते धकारः दकारः वा इति मूले एकवारं पुनः अन्विष्यताम्। कुत्र स्वामिचरणः अस्य मूलपाठे मूलश्लोके मूलश्लोके अस्ति स्वामिचरणः पूर्वाचार्यैः कलुषितं श्रीकण्ठेन प्रसाद्यते द्यकारः प्रसाद्यते दकारः द्य अस्ति स्वामी प्रसाद्यते। जी तो स्वामी यथा स्फुटावलोकनक्षमम् एव नयनं प्राक् कैश्चन पुराणाचार्य पदव्यपदेशकैः ऋषगभिरहिताञ्जनान अंजनदानादिना कलुषीकृतम्। जी यथा स्फुटवलोकनक्षमम् एव नयनं प्राक् कैश्चन पुराणाचार्य पदव्यपदेशकैः भिषग्भिः अंजनदानादिभिः कलुषीकृतं भिषग्वर्णेन तत्र कलुषीकृतं भिषग्वरेण हिताञ्जनदानादिना प्रसाद्यते। तद्वदित्युत्तर अर्धस्य अर्थः स्फुट अवलोकनक्षममेव नयं तत्र नयनेषु नेत्रयोः काचित् कस्याचित् विकृतेर असति अपि सम्यक् सूक्ष्मेक्षिकया दर्शनादि सौकर्याय कश्चित् वृषक अंजनादिदानेन तस्य प्रसादनं करोति। तत्र तद्वदेव हिताञ्जनदानादिना प्रसाद्यते तद्वद इति उत्तरस्य अर्थः उत्तरश्लोकस्य अर्थः। प्रत्यार्थः जी जी स्वामी पूर्वाचार्यैः कलुषितं वस्य पूर्वाचार्यैः पूर्वाचार्यैः यतो हि अस्मदाचार्याणाम् उल्लेखः अत्र महता सम्भ्रमेण क्रियते। केचित्सु स्थलेषु समन्वयः अपि सम्यक् भवति। अतैव पूर्वाचार्यः अत्र यतो बोधायनः भविष्यति अथवा भर्तृप्रपञ्चः भविष्यति। जी स्वामी भर्तृप्रपञ्चमतेऽपि प्राचीनैर्व्याख्यातृभिः व्याससूत्रजातं प्राचीनैर्व्याख्यातृभिः ब्रह्मसूत्राणां प्राचीनैः व्याख्यातृभिः शाक्यर्भाष्ये स्वामिचरणः प्राचीनः एव अस्माकं सम्प्रदायभाष्यः अपि प्राचीनः एव अस्ति। अत्र पूर्वाचार्यैः इति स्थाने वृद्धवैद्यैरिति पाठः क्वचित् दृष्टः। वृद्धवैद्यैः जी स्वामी उससे पूर्ववर्ती कश्चित् भाष्यं भविष्यति तत् इदानीं न उपलभ्यते न च जनैः अधीयते। केचन ये भाष्यवाक्य व्याहरणानि एव तावत् उपलभ्यन्ते। जी कलुषितम् इत्यनेन प्राचीनभाष्यादिग्रन्थानां सामान्येन उद्घाटितमपि सूत्राक्षरान् अननुसारित्वं तत्तत् सूत्रव्याख्यानावसरे विशिष्य भाष्यकृता नोद्घाटयिष्यते। तथा सति केषाञ्चिदाग्रह प्रवृत्तानां भाष्यादिग्रन्थवद् इदमपि भाष्यं पौरवभाग्यमात्रवलम्बनं स्यात् न च
तदस्मत्कृतेर्युक्तम् इति स्वशैलीख्यापनाय श्रीकण्ठेन इति स्वनामकीर्तनम्। तर्हि तथा सति केषाञ्चिद् आग्रहप्रवृत्तानां भाष्यादिग्रन्थवत् इदमपि भाष्यं पौरोभाग्यं पुरा पौरोभाग्यं पुरतः येषां भाग्यमात्रम् अवलम्बनं स्यात् न च तदस्मत्कृतिर्युक्तं तो तस्मात् अस्माभिः केवलं ये प्राचीनानां भाष्ये दुराग्रह गृहीताः सन्ति आग्रहप्रवृत्तानां भाष्याणां तो तदस्माकं पौरोभाग्यमात्रावलम्बनम् अस्माभिः नास्ति न च तदस्मत्कृतिर्युक्तं स्वशैलीख्यापनाय श्रीकण्ठेन इति स्वनामकीर्तनं तदस्माकं कृते युक्तमपि नास्ति और तेषाम् अनुसरणं तत्र केवलं पूर्वाग्रहमात्रम् अवलम्ब्य तेषां भाष्यं वयं नानुसरामः और श्रीकण्ठेन इति स्वनामकीर्तनं ग्रस्तस्य कालकूटस्य कंठे नियमन प्रयुक्तात् धवलस्य कंठस्य नैल्यकृतपरभाग शोभा अत्र श्रीकण्ठभाष्यं श्रीनाम इदानीं भगवतः कालकूटं स्वकण्ठे धारितं तद्वद् कंठे नियमन प्रयुक्ता धवलस्य कंठस्य नैल्यकृतपरभाग शोभा तो तत्र श्री सकल्माशः कंठो कंठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यः भुवन भयभंग व्यसनिनः व्यसनिनः। जी स्वामित्रं। यस्य एकः अतीव संग्रह श्लोकः वर्तते ये मंगलाचरणम् अस्य गूढ़ार्थदीपिकालोके यस्यामानि गले पयोधिमत समुद्रमतन प्रोद्भासि भेद यस्यामानि गले पयोधि समुद्रमथन प्रोद्भासि भेदां पराम यस्यामानि गले पयोधिमथन प्रोद्भासि भेदां पराम ये बहुता कदाचित स्मृति रामचंद्र महाभागा यस्यामानि गले पयोधिमथन प्रोद्भूत हाला पयोधिमथन समुद्रवतन प्रोद्भूत हाला ज्वाला दुस्त जगत्रयी भयहर यैवानिपीतं सुरैः दैवैराशु निगीर्ण भक्त जनता दुःखालय प्रोद्भवत् धूमोत्पादित कज्जलम भगवते तस्मै नमः सर्वदा एवम् आचार्य सत्य ये न भगवत अहो आचार्य स्मृतं भवद्भिः सर्वम् आचार्य येषां कंठे यस्य अमानि गले पयोधिमतन अमानि ये कृष्णवर्णं तो तत्र नीलिमा श्रीकण्ठ पदम् इति स्वगुरोः श्रीकण्ठ पदं याचिख्यासुना अपय्य दीक्षितेन अस्य महता विस्तारः अग्रे वक्ष्यति परपदे परमदे दूषणम् अनूद्य स्वमतं या स्थापयितुम् इच्छति तत्कदाचित् तस्य शिष्याणां बुद्ध्यादौ सम्यक्तया तस्य अवस्थितिर्न भवति इति कृत्वा एभ्यः अन्यत्र सर्वेषां सूत्रादिकालुष्यम् अनुद्य तत्र महत्कृष्टत्वादिदोषम् अनुद्य व्याकरण दिशा अपि तत्र अध्याहारादि महत्क्लेशम् उक्त्वा इदानीं तस्य ब्रह्मसूत्राणाम् एतानपेक्ष उत्कृष्टत्वं स्थापयति तो तत्र भंग्या शैली इत्यादि रीत्या श्रीकण्ठ इति स्वगुरोः श्रीकण्ठ इति ग्रन्थ भाष्यकर्तुः नाम भाष्यकारः नामतोऽपि श्रीकण्ठः और वस्तुतः अपि भगवान् शिवसदृशः सर्वज्ञकल्पः वर्तते इत्यस्य श्रीकण्ठ इति पदस्य अतीव विस्तीर्णां व्याख्यां तत्र प्रस्तौति तत् श्वः अध्येष्यामः। ओम नमो अहं पदार्थाय लोकानां सिद्धिहेतवे
चिदानंदरूपाय शिवाय शिवाय परमात्मने ओम नमः शिवाय सततम पंचकृत्य विधायिने चिदानंद चिदानंद घन स्वात्म परमार्थावभाषे शायद नारायण